श्रीमात्रे नमः आरमि किल वार्गं गजाननम् अनेकदन्तं भक्तानाम् एकदन्तम् उपास्महे श्रीमहागणपतये नमः गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां श्रीदक्षिणामूर्तये नमः अस्मद्गुरुचरणारविन्दाभ्यां नमः पीताम्बरं करविराजितचक्र गौमोदकी सरसिजं करुणासमुद्रं वराधासहायम् अतिसुन्दरमन्दहासं अनिशं कृति भावयामि हि श्रीमन्नारायणीयं दशकम्टिसिक्स् भगवद्विभूतयः कर्म ज्ञानकर्म भक्तियोगः त्वं हि ब्रह्मैव साक्षात् परमुरुमहिमन् अक्षराणाम् अकारः तारो मंद्रेशु राज्ञा मनुरसी मुनिशो त्वंब्रगो नारदोपि प्रह्लादो धानवानां पशुजो च सुरभिः पक्षिणां वैनदेयः नागानां अस्य नन्तः सुरसरिदभि च श्रोदसां विश्वमूर्ते ब्रह्मण्यानां बलिस्वं

त्वद्विबोधम् विशुद्धं ज्ञानं कर्माभिभक्तिः हृदयमिह भवत् प्रापकं तत्र तावद् निर्विन्नामशेषे विषयैह भवेत् ज्ञानयोगेऽधिकारः सक्तानां कर्मयोगः

अन्त एवाप्नुवन्ति दूरस्थः कर्मयोगोऽपि च परमफलेनवयम् भक्तियोगः त्वामूलादेव हृत्यः त्वरितमयि भवत् प्रापको वर्धता मे ज्ञानायैवादियत्नम् मुनिरबवदते ब्रह्मतत्त्वं तु शृण्वन्

चित्तेलेषार्जि सिद्धार्थ क्षयविमलमधीरनुद्यमानो जनौ गहि प्रागेवम प्रागविप्रो नकलु मम जनह कालकर्मग्रहवा चेतोमे दुःख हेतुहो तदि गुणगणं उक्त्वा शांतो गदस्वा मम च गुरुविभो

पवनपुरपते हन्दमेरुन्धिरोगान् सर्वत्र गोविन्द नाम सङ्कीर्तनं गोविन्द गोविन्द ओम् नमो भगवते वासुदेवाय श्री हरिये नमः श्री हरिये नमः श्री हरिये नमः श्रीमात्रे नमः दशकम्योगम्परं अक्षराणामकारः तारो मन्त्रेषु राज्ञा मनुरसि मुनिषु त्वं भ्रुपुर्ना रतोऽपि तानवानां पक्षुषु च सुरभि पक्षिणां वै न नागानामस्य नन्द सुरसरितभिश्च स्रोदसां विश्वमूर्ते ब्रह्मज्ञानां फलित्वं क्रतुषु च

ज्ञानं कर्मा विभक्तिस्त्रितयमिह भवत् प्रापकं तत्र तावत् निर्भिन्नानाम् अशेषे विषयैः भवेत् ज्ञानयोगे अधिकारः सक्तानां कर्मयोगस्त्वयि विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तम् विरक्तस्त्वयि च सत्रुतरसा भक्तियोगोष्यमीषा ज्ञानम् त्वद्भक्ताम् वलकु सकृतवचात् मर्त्यलोके लभन्ते तत्रैव जन्म स्पृहयति भगवन् नागो नारको वा आविष्टम् माम् तु दैवात् भवजलनिति वोतायिते मत्यदेः त्वम् कृत्वा कर्णधारम् गुरुमनुगुण वातायुस्तत्तारयेताः अव्यक्तम् मार्गयन्तशुतिरभिरभिनय केवलज्ञानलुप्ताः क्लिश्यन्ते सिद्धिं बहुतरजनुषा अन्ध एवाप्नुवन्ति दूरस्त दूरस्थकर्मयो कोऽपि च परमफले नन्वयम्भक्तियोगः मूला देव हृदयः त्वरितमयि भवत्प्राप गो वर्तता ज्ञानायैवादि यत्नम्वपतते तु तुशृण्वन् गाढान् त्वत्पादभक्तिं शरणमयति यः तस्य मुक्तिकराक्रे स्वध्यानबीहतुल्या पुनरसुकरता चित्तसाञ्चल्यहेतो अभ्यासदाश्रु सत्यम् तदपि भषयितुम् त्वकृचारुताप्याम् निर्भिन्नः कर्ममार्गे खलु विषमतमे त्वक्खातौ च अयि भुवनपते नैव शक्नोमि हातुम्

విో మమక్రహ దుఃేతుం భావత్సారీ ఉాంతో కదస్వాం మమర్విపో తాతృశీ చిత్త శాంతి ऐलप्राकुर्वशीम् प्रत्यति विवशमाना सेवमानाश्चिरन्ताम् गाढम् निर्मिद्य भूयो युवति सुखमितं क्षूत्रम् एवेति गायन् त्वत् प्राप्य पूर्ण भवनपुरपते हन्दमे रुन्तिगा नारायणाखिल भगवन् नमस्ते सर्वत्र गोविन्दनाम सङ्गीर्तनं गोविन्द गोविन्द ॐ तत्सति श्रीमन्नारायणीये षण्णवतितमं दशकं समाप्तं रम रमण गोविन्द